श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 95 ध्यानयोगः आदौ हैरण्यगर्भीं तनुम् अविकलजीवात्मिकाम् आस्थितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा चित्तं तावत् गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीत् सन्ति श्रेयांसि भूयांस्यभिरुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ताः बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वञ्जाचख्याथ सख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युताशस्य चाशाः सर्वास्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धीश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैः इन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चं त्वद्भक्त्योगे तदैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणां चित्तार्द्रीभावमुच्चैः वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुद्धेत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः त्वद्गाथा स्वादसिद्धाञ्जन सततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्ष पूरकाद्यैः जितपवनपथश्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दार्द्रं कौस्तुभश्रीपरिगत वनमालोरुहाराभिरामं श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरम् अम्भोरुहललितपदं भावयेऽहं भवन्तम् सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्नीशचित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः
परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम्। इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे। त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।